श्री उच्छिष्टगणपतिस्तोत्रम्। देव्योवाच नमामि देवं सकलार्थदन्तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि सृष्टिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन युक्तं षडक्षरात्मानमनल्पपुष्पं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भेरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिशिच्यते यः गण्डस्तुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रम् शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजूटतटे सदैव भागीरथी तत्र कुतूहलेन विहर्तु कामः स महीन्द्रपुत्रा निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घे क्रीडन् कुमारं जितवान् निजेन कारेण चोत्तल्यननर्तरम्यं दन्तावलास्यो भयतः स पायात् अगस्त्योच्चैर्हरिणाभिपद्मं ददर्श तत्राशुकरेण तश्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नान्तु गुञ्जद्भ्रमरावलिङ्गै तं श्रोत्रताले परपाशयन्तं स्मरेद्वजास्यं निजवत्सरोजे विश्वेशमौलिस्थितिजन्मकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हंस्तिमुखः सपायात् स्तम्भेरमास्यं घृषिणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्यायेत् स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचो स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेशौ कलभाननोऽस्तु सिञ्चामनागं शिशुभावमात्मं केनापि सत्कारणतो धरित्यां वक्तारमाद्यं नियमादिकानं लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाच्छा सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनशक्तमेकं नमामि कान्तं द्विरदाननं तं हेरम्ब उद्यन्द्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरारां भक्तजनाश्च सर्वान् स पातुरस्थासु सदा गजास्य द्वैपायनोक्तानि स निश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधाविभास्ये वेलाजलेलम्बपतिः प्रभीतः विचिन्त्य कश्चेति सुरास्तदातं विश्वेश्वरं वाग्भिरभीष्टुवन्ति वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्या मददस्तुतीनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणो परं रूपमसौ सपायात् इमां स्तुतिं यः पठतिह भक्त्या समाहितः प्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्त दारिद्र्यसङ्घं स विदारयेन्नः इति श्रीरुद्रयामलतन्त्रे
हरगौरी संवादे उच्छिष्टगणेशस्तोत्रं सम्पूर्णम्। अथ श्रीऋणविमोचन महागणपतिस्तोत्रम्। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। फालनेत्रं फालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं त्रिहरणं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। इति ऋणविमोचन महागणपतिस्तोत्रम्। देव्योवाच नमामि देवं सकलार्थदन्तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि सृष्टिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन युक्तम् षडक्षरात्मानमनल्पपुष्पं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये। वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भेरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये। भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिशिच्यते यः गण्डस्तुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रम्। शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः। पितुर्जटाजूटतटे सदैव भागीरथी तत्र कुतूहलेन विहर्तु कामः समहीन्द्रपुत्रा निवारितः पातु सदा गजास्यः। लम्बोदरो देवकुमारसङ्घे क्रीडन् कुमारं जितवान् निजेन कारेण चोत्तल्यननर्तरम्यं दन्तावलास्यो भयतः सपायात्। अगस्त्योच्चैर्हरिणाभिपद्मं ददर्श तत्राशुकरेण तश्च उद्धर्तुमिच्छन्विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः। निरन्तरं संस्कृतदानपट्टे लग्नान्तु गुञ्जद्भ्रमरावलिं वै तं श्रोत्रताले परपाशयन्तं स्मरेद्वजास्यं निजवत्सरोजे। विश्वेशमौलिस्थितिजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हंस्तिमुखः सपायात्। स्तम्भेरमास्यं घृषिणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्यायेत् स्वचित्ते सकलेष्टदं तम्। सभीष्म मातुर्निजपुष्करेण जलं समादाय कुचो स्वमातुः प्रक्षालयामास षडाश पीतौ स्वार्थं मुदेशौ कलभाननोऽस्तु।
सिञ्चामनागं शिशुभावमात्मं केनापि सत्कारणतो धरित्याम् वक्तारमाद्यं नियमादिकानं लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाच्छा सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनशक्तमेकं नमामि कान्तं द्विरदाननं तं हेरम्ब उद्यन्द्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन्सुरारां भक्तजनाश्च सर्वान् स पातुरस्थासु सदा गजास्य द्वैपायनोक्तानि स निश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधा विभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कश्चेति सुरास्तदातं विश्वेश्वरं वाग्भिरभीष्टुवन्ति वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्या मददस्तुतीनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणो परं रूपमसौ सपायात् इमां स्तुतिं यः पठतिह भक्त्या समाहितः प्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्त दारिद्र्यसङ्घं स विदारयेन्नः इति श्रीरुद्रयामलतन्त्रे हरगौरीसंवादे उच्छिष्टगणेशस्तोत्रं सम्पूर्णम्। अथ श्रीऋणविमोचन महागणपतिस्तोत्रम्। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये फालनेत्रं फालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं त्रिहरणं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति इति ऋणविमोचन महागणपतिस्तोत्रम्। देव्योवाच नमामि देवं सकलार्थदन्तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि सृष्टिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन युक्तं षडक्षरात्मानमनल्पपुष्पं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भेरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिशिच्यते यः गण्डस्तुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रम् शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते
चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजूटतटे सदैव भागीरथी तत्र कुतूहलेन विहर्तु कामः स महीन्द्रपुत्रा निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घे क्रीडन् कुमारं जितवान् निजेन कारेण चोत्तल्यननर्तरम्यं दन्तावलास्यो भयतः सपायात् अगस्त्योच्चैर्हरिणाभिपद्मं ददर्श तत्राशु करेण तश्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नान्तु गुञ्जद्भ्रमरावलिङ्गै तं श्रोत्रताले परपाशयन्तं स्मरेद्वजास्यं निजवत्सरोजे विश्वेशमौलिस्थितिजन्मकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हंस्तिमुखः सपायात् स्तम्भेरमाश्चं घृषिणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्यायेत् स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचो स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेशौ कलभाननोऽस्तु सिञ्चामनागं शिशुभावमात्मं केनापि सत्कारणतो धरित्यां वक्तारमाद्यं नियमादिकानं लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाच्छा सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनशक्तमेकं नमामि कान्तं द्विरदाननं तं हेरम्ब उद्यन्द्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन्सुरारां भक्तजनाश्च सर्वान् स पातुरस्थासु सदा गजास्य द्वैपायनोक्तानि स निश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधा विभास्ये वेलाजलेलम्बपतिः प्रभीतः विचिन्त्य कश्चेति सुरास्तदातं विश्वेश्वरं वाग्भिरभीष्टुवन्ति वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्या मददस्तुतीनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणो परं रूपमसौ सपायात् इमां स्तुतिं यः पठतिह भक्त्या समाहितः प्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्त दारिद्र्यसङ्घं स विदारयेन्नः इति श्रीरुद्रयामलतन्त्रे हरगौरीसंवादे उच्छिष्टगणेशस्तोत्रं सम्पूर्णम्। अथ श्रीऋणविमोचन महागणपतिस्तोत्रम्। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये फालनेत्रं फालचन्द्रं पाशाङ्कुशधरं विभुं
चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं त्रिहरणं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। इति ऋणविमोचन महागणपतिस्तोत्रम्। देव्योवाच नमामि देवं सकलार्थदन्तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि सृष्टिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन युक्तं षडक्षरात्मानमनल्पपुष्पं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये। वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भेरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये। भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिशिच्यते यः गण्डस्तुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रम् शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजूटतटे सदैव भागीरथी तत्र कुतूहलेन विहर्तु कामः समहीन्द्रपुत्रा निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घे क्रीडन् कुमारं जितवान् निजेन कारेण चोत्तल्यननर्तरम्यं दन्तावलास्यो भयतः सपायात् अगस्त्योच्चैर्हरिणाभिपद्मं ददर्श तत्राशुकरेण तश्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नान्तु गुञ्जद्भ्रमरावलिङ्गै तं श्रोत्रताले परपाशयन्तं स्मरेद्वजास्यं निजवत्सरोजे विश्वेशमौलिस्थितिजन्मकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हंस्तिमुखः सपायात् स्तम्भेरमास्यं ऋषीणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्यायेत् स्वचित्ते सकलेष्टदं तं सभीष्म मातुर्निजपुष्करेण जलं समादाय कुचो स्वमातुः प्रक्षालयामास षडाश पीतौ स्वार्थं मुदेशौ कलभाननोऽस्तु सिञ्चामनागं शिशुभावमात्मं केनापि सत्कारणतो धरित्यां वक्तारमाद्यं नियमादिकानं लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाच्छा सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनशक्तमेकं नमामि कान्तं द्विरदाननं तं हेरम्ब उद्यन्द्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन्सुरारां भक्तजनाश्च सर्वान् सपातुरस्थासु सदा गजास्य द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधाविभास्ये वेलाजलेलम्बपतिः प्रभीतः विचिन्त्य कश्चेति सुरास्तदातं विश्वेश्वरं वाग्भिरभीष्टुवन्ति वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्या मददस्तुतीनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणो परं रूपमसौ सपायात् इमां स्तुतिं यः पठति ह भक्त्या
समाहितः प्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्त दारिद्र्यसङ्घं स विदारयेन्नः इति श्रीरुद्रयामलतन्त्रे हरगौरीसंवादे उच्छिष्टगणेशस्तोत्रं सम्पूर्णम्। अथ श्रीऋणविमोचन महागणपतिस्तोत्रम्। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तम् एकं ब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये फालनेत्रं फालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं त्रिहरणं स्तोत्रं सन्ध्यायां यः पठेन्नरः षड्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति इति ऋणविमोचन महागणपतिस्तोत्रम्।